श्रीगुरुभ्यो नमः मार्ताण्डस्तोत्रम् गाढान्धकारहरणाय जगद्धिताय ज्योतिर्मयाय परमेश्वरलोचनाय मन्देहदैत्यभुजगर्वविभञ्जनाय सूर्याय तीव्रकिरणाय नमो नमस्ते छायाप्रियाय मणिकुण्डलमण्डिताय सूरोत्तमाय सरसीरुहबान्धवाय सौवर्णरत्नमकुटाय विकर्तनाय सूर्याय तीव्रकिरणाय नमो नमस्ते संज्ञावधूहृदयपङ्कजषट्पदाय गौरी सपङ्कजभवाच्युतविग्रहाय लोके क्षणाय तपनाय दिवाकराय सूर्याय तीव्रकिरणाय नमो नमस्ते सप्ताश्वबद्धशकटाय ग्रहाधिपाय रक्ताम्बराय शरणागतवत्सलाय जाम्बूनदाम्बुजकराय दिनेश्वराय सूर्याय तीव्रकिरणाय नमो नमस्ते हाम्नाय भारभरणाय जलप्रदाय तोयापहाय करुणामृतसागराय नारायणाय विविधामरवन्दिताय सूर्याय तीव्रकिरणाय नमो नमस्ते मार्ताण्डस्तोत्रमु सम्पूर्णं शुभम्